पृथोस्तु नप्ता पृथुधर्मकर्मीनबर्हिर्युवतौ शतद्रुतौ प्रचेतसो नाम सुचेतसुता नजीजनत्वत्करुणां गुरन् इव पितुः शुसृक्षा निरतस्य शासनात् भवत्तपस्याभिरता दशापि ते पयोनिधिं पश्चिममेत्य तत्तटे सरोवरं सन्ददृशुर्मनोहरम् तदा भवत्तीर्थमिदं समागतो भवो भवल्सेवकदर्शनादृतप्रकाशमासाद्यपुरप्रचेतसामुपादिशत् भक्तता मस्ता वस्तावम् स्तावम् जबंदस्तमामी जलांतरे भवन्तमासे विषतायुतम् समां भवल सुगास्वादर साधमीष्टवियन बभुवकालो ध्रुवबन्न शिख्रता स यज्ञहिंसा निरतोऽपि पावित पितापि तेषां गृहयात नारदप्रदर्शितात्मा भवदात्मतां ययौ कृपाबलेनैव पुरप्रचेतसां प्रकाशमागा पतगेन्द्रवाहन विराजिचक्रादिवरायुधां सुभिर्भुजाभिरष्टाभिरुदञ्चि तद्युती प्रचेतसां तावदयाच तामपि त्वमेव कारुण्यभराद्वरानदा भवद्विचिन्तापि शिवाय देहिनां भवत्वसौ रुद्रनुतिश्च कामदा अवाप्य कान्तां तनयां महीरुहां तयारमध्वं दशलक्षवत्सरीं सुतोस्तु दक्षो ननु तत्क्षणाच्च मां प्रयास्यधेति न्यगदो मुदैवतान् ततश्च ते भूतलरोधिनस्तरून् कृथादहन्तो द्रुहिणेन वारिता द्रुमैश्च दत्तां तनयामवाप्य त्वदुक्तकालं सुखिनोभिरेमि रे अवाप्य दक्षं च सुतं कृताध्वरा प्रचेतसो नारदलब्धया धिया अवापुरानन्दपदं तथाविध त्वमीश वातालयनाथ पाहि